येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं कियत्पर्यन्तं पठितवन्तः? अनुशतिकादीनां च 1438। अनुशतिकादीनाम् इति सूत्रं तु जातम् अस्माकं, सत्यं न? आम्। अस्तु, अनुशतिकादीनाम् इति तत्र अभवत्। तदा वयम् इदानीम् अस्माकम् अग्रिमसूत्रमस्ति। तत्र देविका शिंशपादित्यवाग्दीर्घसत्र श्रेयसाभात् अभात् इति अस्ति खलु? श्रेयसाम् आत् इति अस्ति, श्रेयसामात् इति अस्ति, श्रेयसामात् इति। किमस्ति? देविका शिंशपा दित्यवाट् दीर्घसत्र श्रेयसाम् इति तत्र एवम् अवगन्तव्यम्। किं किमस्ति? देविका शिंशपा दित्यवाट् दीर्घसत्र श्रेयसाम् इति। आत् इति भवति। आत् तत्र किति इति अनुवर्तते, तत्सर्वम् अनुवर्तते। सप्तमाध्यायस्य सूत्रमस्ति, सप्तमाध्यायस्य तृतीयपादस्य सूत्रम् एतत्। तथा एवमस्ति, येषां पञ्चानां वृद्धिप्राप्तौ आदेः अचः आत् स्यात् नीति नीति किति च परे इति। एते पञ्चशब्दाः। देविका, पुनः किं किमस्ति तत्र? देविका अस्ति, शिंशपा अस्ति, अनन्तरं दित्यवाट् इति शब्दः अस्ति, अनन्तरं दीर्घसत्र इति शब्दः अस्ति, तदनन्तरं किम् अस्ति पुनः? दीर्घसत्र श्रेयस्। एते पञ्चशब्दाः। एतेषां प्रथम अचः किं भवति? यत्र वृद्धि भवितुमर्हति तत्र वृद्धेः स्थाने, वृद्धे प्रसङ्गे सति तत्र किं भवति? आत् भवति। दीर्घः अकारः, आकारादेशः भवति इत्यर्थः। येषां पञ्चानां वृद्धिप्राप्तौ, यदा वृद्धिप्रसङ्गे, एतेषां पञ्चशब्दानां वृद्धिप्रसङ्गे यत्र वृद्धिः भवितुमर्हति, यदा किति निति निति च इति वृद्धिप्रसङ्गः यत्र भवति तत्र किं भवति? आतेः अचः आत् स्यात्, आकारः आदेशः भवति इत्यर्थः। एतेषां उदाहरणानि वयं पश्यामः। दाविकम् इति उदाहरणमस्ति तत्र। दाविकम् इति उदाहरणं। दाविकम् इत्युक्ते देविका नदी अस्ति। देविका इति नदीवाचकः शब्दः। देविका इति काचित् नदी। देविका इति नदी अस्ति। देविकायाम् उद्भवम् इत्यर्थे
देविकायां भवम् इत्यर्थे देविकायां भवम् इत्यर्थे किं भवति? दाविकम् इति रूपं भवति। देविकायां भवम् इति अर्थे अण् प्रत्ययः भवति। देविका अ देविका अ देविका आ इति भवति। तर्हि अत्र आदिवृद्धिः भवितुमर्हति, कारणम् अत्र णित् अस्ति। तर्हि आदिवृद्धिः भवितुमर्हति, अर्थात् वृद्धिप्रसङ्गः अस्ति तत्र। तेन कारणेन वृद्धिः न भवति, दैव इति न भवति। तत्र दे इत्यस्य स्थाने अकारः आदेशः भवति। तर्हि किं भवति? दा इति रूपं भवति। दा। तर्हि देविका इत्यस्य स्थाने दाविका इति भवति। पुनः ककारोत्तर अकारस्य लोपः। तर्हि दाविक अदाविक इति दाविकम् इति रूपं भवति। दाविकम् इति रूपं भवति। तत्र देविका कूले भवाः इत्यपि एकः शब्दः दत्तः अस्ति। देविका कूले भवाः दाविका कूलाः शालयः इति स शब्दः अन्येन शब्देन सह भवति चेदपि तत्रापि एवं भवति। अत्र किम् अस्ति? उत्तरपदवृद्धिः तु नास्ति एव। तद् दर्शयितुम् अत्र दाविका कूलः इति भ्रमनिवारणाय अपरः कश्चन शब्दः दत्तः। अर्थात् किमर्थं? देविका कूले भवाः इत्यर्थे दाविका कूलाः शालयः इति प्रयोगः। तत्र उत्तरपदवृद्धिः नास्ति, अयं सः सन्दर्भः नास्ति। उत्तरपदवृद्धिः अत्र न भवति इति दर्शयितुम् आचार्यः अत्र एतद् उदाहरणं दत्तवान्। दाविका कूलाः शालयः इति। दाविका कूलाः शालयः। तत्र एवमेव अस्ति। देविका नद्या देविका कूले भवाः। कूले इति तटमित्यर्थः। कूलशब्दस्य तट इत्यर्थः। देविका कूले, देविका नदी, देविका नद्याः तटे भवाः इत्यर्थे किं भवति? तत्रापि एवं भवति। किं तत्र अण् प्रत्ययः भवति, तत्र आदिवृद्धिः भवितुमर्हति, तस्य स्थाने आकारः। एवमेवं दाविका कूलाः शालयः इति। दाविका कूलाः शालयः इत्यर्थः। शिंशपायाः विकारः शांशपः। शिंशपायाः विकारः शांशपः। चमसः। यदा वस्तुतः यज्ञपात्रे यज्ञेषु एतस्य प्रयोगः भवति। यदा शांशपः चमसः। यदा शिंशपावृक्षस्य काष्ठेन चमसस्य निर्माणं करोति, तेन चमसा तत्र यज्ञे आहुतिसमर्पणं करोति। तर्हि तत् चमसः नाम अस्ति किं? शांशपः इति। शांशपः चमसः इति अस्ति। शांशपः चमसः। तर्हि शांशपशब्दः कथं व्युत्पद्यते? शिंशपायाः विकारः इति। शिंशपायाः विकारः इति। शिंशपायाः विकारः इत्यस्मात् शिंशपायाः शिंशपा इति शब्दः भवति। शिंशपा इति शब्दात् किं भवति? शिंशपा शब्दात् अण् प्रत्ययः भवति। शिंशपा शब्दात् अण् प्रत्ययः भवति। अण् प्रत्ययः भूत्वा शिंशपा शब्दात् अन्य प्रत्ययः भवति। अन्य गणे अस्ति। आम्।
अन्यप्रत्ययः भवति। तत्र इतोपि अस्ति किञ्चित् कारणं तत्र किमर्थं तत्र तत्र पलाशादिभ्यो वा इति तत् अस्ति इतोपि एकं नियमः तत्र अस्ति पलाशादिभ्यो वा इति अन्यप्रत्ययः भवति तत्र विकल्पेन इति अन्य तदेव तर्हि शिंशपा शिंशपा अन्य स्वरभेदार्थमेव अण्ण भवति चेदपि अन्य भवति चेदपि रूपे तु भेदः नास्ति केवलं स्वरभेदः भवति तत्र स्वरभेदः एव भवति अन्यत् किं कारणं नित् भवति चेदपि आदिवृद्धिः भवति नित् भवति चेदपि आदिवृद्धिः भवति तत्र तु संशयः नास्ति तर्हि तत्र पलाशादिगणपठितशब्दाः अस्ति इति कृत्वा तत्र पुनः तत्र आदिवृद्धिः भवितुमर्हति बाधित्वा अनेन सूत्रेण आकारादेशः तर्हि किं भवति शिम् इत्यस्य स्थाने शाम् इति भवति इकारस्य स्थाने आकारः भवति तर्हि शांशप इति भवति शांशप इति भवति तस्मात् सुप्रत्यय आदेशे अण्ण सुप्रत्यय रुक्ते सर्गे शांशपः इति रूपं भवति शांशपः इति दित्यौहायितं दात्यौहम् इति तत्र अग्रिमः शब्दः अस्ति किमस्ति दित्यौहः इति शब्दः अस्ति अतः दित्यौहः इत्युक्ते कः अर्थः यदा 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 किं वदति वत्सः बचडा बचडा तर्हि तस्य यदि वर्षद्वयस्य एतद् भवति तर्हि तस्य कः अर्थः भवति दित्यौहः इत्युच्यते तर्हि तस्य विवरणं तु अधिकं मनोरमायां तु तथा अस्ति वा एकवारं पश्यतु आम् दित्यवाह इति शब्दः अस्ति दित्यवाह यदा अनड्वाह इत्यादिकं वयं वदामः खलु एवम् अत्र अस्ति दित्यवाह शब्दात् तस्य इदम् इति अणि वाह शब्दस्य उठ इति सम्प्रसारणं दित्यौह इति रूपं भवति पूर्वरूपम् एत्येतद् युट्सु इति वृद्धि तत्र दित्यौह शब्दस्य निष्पत्तिं तत्र वदति मूलशब्दः अस्ति दित्यवाह मूलशब्दः अस्ति दित्यवाह इति मूलशब्दः दित्यवाह इत्युक्ते द्विवर्षीयः वत्सः इत्यर्थः द्विवर्षीयः वत्सः तस्मात् दित्यवाह शब्दात् अण् प्रत्ययः दित्यवाह शब्दात् अण् प्रत्ययः तर्हि दित्यवाह अ तत्र वाह ऊठ इति एकं सूत्रमस्ति सन्धिविषयकमस्ति वाह ऊठ इति अनन्तरं भवन्तः द्रष्टुं शक्नुवन्ति षष्ठाध्याये चतुर्थपादे 132 सूत्रसंख्या षष्ठाध्याये अस्ति वाह उठ इति सम्प्रसारणविधायकं सूत्रमस्ति सम्प्रसारणं इको एनर्जी इति वयं वदामः इको एनर्जी इत्यस्य विपरीतं भवति चेत् सम्प्रसारणं भवति यकार वकार इकार इकारस्य स्थाने यकारः उकारस्य स्थाने वकारः एवं ऋकारस्य स्थाने रेफम् अनन्तरं ऋवर्णस्य स्थाने ल इति भवति किं यणादेशः तस्य विपरीतं भवति चेत् वकारस्य स्थाने उकारः भवति चेत् सम्प्रसारणं भवति यकारस्य स्थाने इकारः भवति इग्यणसम्प्रसारणम् इति सूत्रम् इग्यणसम्प्रसारणम् इति तत्र सूत्रमस्ति तर्हि तत्र इदानीं किं भवति दित्यवाह इत्यस्य वकारस्य स्थाने सम्प्रसारणं भवति तर्हि कथं भवति दित्य उ दित्य उ अनन्तरम् आ अस्ति तत्र वाह इत्यस्य आकारः आ अनन्तरं ह भवन्तः तद् नोट् कृत्वा स्थापयन्तु प्रक्रिया दित्य दित्य उ आ ह इति भवति
दित्य उ आ ह इति अण् प्रत्यय। दित्य इदानीं किं भवति? तर्हि दित्य उ आ इति भवति। तत्र किं भवति? उ अनन्तरम् आ तयोः द्वयोः मिलित्वा तत्र पूर्वरूपे एकादेशः भवति। पूर्वरूपे एकादेशः भवति उ आ। तर्हि किं भवति? दित्य ऊ ह, दित्य ऊह इति भवति। दित्य ऊह इति भवति। तथा पुनः अग्रिमं सूत्रं तत्र एकमस्ति। तर्हि वाह ऊठबोध, तदनन्तरं सम्प्रसारण ऊठबोध, तदनन्तरं पुनः किं भवति? पूर्वरूपं भवति। तदनन्तरम् एत्येतद्यूट्सु, एत्येतद्यूट्सु इति सूत्रेण, एत्येतद्यूट्सु इति सूत्रेण तत्र वृद्धि भवति। तर्हि अकार उकार दित्य इति शब्दस्य अकारः अनन्तरम् उ तत्र मिलित्वा वृद्धि भवति दित्यौह, दित्यौह इति भवति। दित्यौह आ दित्यौह। पुनः इदानीं देविका इत्यादि अनेन सूत्रेण तत्र किं भवति? तत्र आदौ वृद्धि भवितुमर्हति, तस्य स्थाने आकारः भवति। तर्हि दात्यौह इति रूपं भवति। दात्यौह इति रूपं भवति। दात्यौह, दात्यौह इति भवति। दात्यौह सुप्रत्यये अमादेशे पूर्वरूपे दात्यौहम् इति। दित्यौहः इदं, दित्यौहः इदम् इति विग्रहे दात्यौहम् इति रूपं भवति। किञ्चित् दीर्घा प्रक्रिया अस्ति, दीर्घा प्रक्रिया अस्ति, कदाचित् कदाचित् भवति एवम्। अनन्तरम् अग्रिममस्ति, अग्रिममस्ति दीर्घसत्रे भवम् अथवा दीर्घसत्रस्य इदम्, दीर्घसत्रस्य इदम् इति विग्रहे, दीर्घसत्रस्य इदम् इति विग्रहे तस्य इदम् इति अण्, तस्य इदम् इति अण्। अत्र सर्वत्र तस्य इदम् अस्ति, तस्य इदम् इति, अर्थात् पूर्वसूत्रेपि तस्य इदम् इति अण्, अत्रापि तस्य इदम् इति अण्। दीर्घसत्रस्य इदम्, दीर्घसत्रो नाम यागविशेषः। यदि यः यागः बहूनि दिनानि चलति तद् दीर्घसत्रम् इत्युच्यते। यथा अस्माकं सिद्धान्तकौमुदीवर्गः एव दीर्घसत्रमस्ति, यदा समाप्तं न भवति शीघ्रं, दीर्घसत्रं चलति। एवं यत्र यत्र दीर्घसत्रं भवति अर्थात् बहूनि दिनानि चलति मम ध्वनिः न श्रूयते वा? श्रूयते। श्रूयते न? मम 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 संशयः जातः। कोऽपि कस्यापि कापि प्रतिक्रिया एव न दृश्यते तत्र। रेकार्डिंग् प्रचलति अतः वदामः वा न वा? न न न वक्तुं शक्नुवन्ति। रेकार्डिंग् अस्ति इति न वक्तव्यम् इति किमपि नास्ति। अस्तु, तथा किमपि नास्ति, तत् लैव् भवति, चिन्ता नास्ति। न न वक्तुं शक्यते, वक्तुम् अहं अस्तु। तत्र दीर्घसत्रमिति, तर्हि दीर्घसत्रे दीर्घसत्रस्य इदम् इति अर्थे दीर्घसत्रशब्दात् तस्य इदम् इति सूत्रेण अण् प्रत्ययः भवति। अण् प्रत्ययः भूत्वा तत्रापि आदिवृद्धिः भवितुमर्हति। तत्र पुनः आदिवृद्धेः स्थाने तं बाधित्वा आकारः भवति। तर्हि दार्घसत्रम् इति भवति। दार्घसत्रम् इति रूपं भवति। तत्र दार्घसत्रम् इति भवति। अग्रिमं किमस्ति? अग्रिममस्ति श्रेयसं, न श्रायसम् इति रूपं भवति।
तत्र दित्योहः इदं दात्योहं दीर्घसत्रे भवं दार्घसत्रं श्रेयसि भवं इत्यर्थे किं भवति श्रायसं श्रेयसि भवम् इत्यर्थे श्रायसम् इति रूपं भवति श्रायसं श्रेयसि भवम् इत्यर्थे श्रायसम् इति रूपं भवति किमपि नास्ति तत्र श्रेयसि भवम् इति कल्याणे भव इत्यादि अर्थे अण् प्रत्ययः श्रेयस् अण् तत्र आदिवृद्धिस्थाने तत्र किं भवति श्रा भवति श्रायस आ श्रायस सुप्रत्ययमादेशे पूर्वरूपे श्रायसम् इति ग्रामात् पर्यनुपूर्वात् इति अग्रिमं सूत्रम् ग्रामात् पर्यनुपूर्वात् परि अनु इति उपसर्गद्वयम् उपसर्गद्वयम् परि अनु तर्हि ग्रामात् परि अनुपूर्वात् ग्रामात् इत्यर्थः परि पूर्वक ग्रामशब्दः अनुपूर्वक ग्रामशब्दः परिग्रामः अनुग्रामः इति तर्हि ग्रामात् पर्यनुपूर्वात् इति द्विपदं सूत्रम् ग्रामात् पर्यनुपूर्वात् इति द्विपदं सूत्रम् ढञ् प्रत्ययः विधीयते ढञ् प्रत्ययः ढञ् इति अनुवर्तते अत्र ढञ् इति अत्र अनुवृत्ति ढञ् इति अनुवर्तते अनन्तरं पुनः किम् अस्ति अव्ययीभावात् इत्यनुवर्तते अव्ययीभावादित्येव इति तत्र उक्तमस्ति सूत्रे अव्ययीभावात् इत्यपि अत्र अनुवर्तते तर्हि तावदेव अस्ति अन्यत् सर्वं स्पष्टं तत्र किमस्ति इदानीं सूत्रार्थं पश्यामः ठञ् स्यात् कुतः ठञ् अव्ययीभावात् तत्र भवः शेषे इत्यादिकं सर्वं यथा पूर्वं भवति परि अनुपूर्वक अव्ययीभावसंज्ञक ग्रामशब्दान्त सप्तमी प्रातिपदिकात् सप्तम्यन्त प्रातिपदिकात् किं भवति भवार्थे ठञ् प्रत्ययः स्यात् इत्यर्थः अन्तःपूर्वपदात् ठञ् इति सूत्रात् तद् अनुवर्तते ठञ् प्रत्ययः अनुवर्तते तस्मात् सूत्रात् अन्तःपूर्वपदात् ठञ् इति सूत्रात् एतद् अनुवर्तते कारणं तद् एतस्य पूर्वसूत्रमस्ति अन्तःपूर्वपदात् ठञ् इति एतस्य पूर्वसूत्रं तथा एतद् वर्तते इत्यर्थः तर्हि किं रूपं भवति तत्र पश्यतु सूत्रार्थः तु स्पष्टः जातः सूत्रार्थः तु स्पष्टः अन्तःपूर्वपदात् इति अभवत् क्षम्यताम् एतद् ग्रामात् पर्यनुपूर्वात् इति उक्तम् तर्हि अत्र किं तत्र परिग्रामं भवः इत्यर्थे परिग्रामं भवः अथवा परिग्रामे भवः इत्यर्थे परिग्रामं भवः इत्येव तत्र परिग्रामं भवः ग्रामस्य समीपे भवः इत्यर्थे परिग्रामं भवः इत्यर्थे परिग्रामशब्दात् ठञ् प्रत्ययः भवति परिग्राम ठञ् प्रत्ययः भवति परिग्राम इक आदेशः परिग्राम इक प्रक्रिया भवन्तः जानन्ति परिग्राम इक आदिवृद्धि पारिग्राम इक इति चैत्य अकारलोपः पारिग्राम इक पारिग्रामिक पारिग्रामिक
अनुग्रामिकः इति अग्रिमम्। अनुग्रामिकः अनुग्रामिकः अनुग्राम शब्दः अनुग्राम शब्दात् ठञ् अनुग्रामं भवः इत्यर्थे समानार्थः। अनुग्रामं भवः इत्यर्थे अनुग्राम शब्दात् ठञ् प्रत्यये यदा परिग्रामे इति आनुग्रामिकः इति रूपं भवति। आदिवृद्धि आनुग्रामिकः इति रूपं भवति। आनुग्रामिकः इति रूपम्। जिह्वामूलाङ्गुलेच्छः इति अग्रिमं सूत्रम्। जिह्वामूलाङ्गुलेः छः इति एतत् सर्वं भवन्तः जानन्ति। एते सर्वे प्रसिद्ध जिह्वामूल्यम् इति शब्दं वयं जानीमः। जिह्वामूल अङ्गुलेः अङ्गुलीयम् इति अङ्गुलीयम् जिह्वामूल छप्रत्ययः भवति। जिह्वामूलशब्दात् अङ्गुलशब्दात् च तत्र किं भवति? तत्र भवः इत्यर्थे छप्रत्ययः स्यात्। जिह्वामूलीय शब्दः अनन्तरं एतत् सूत्रं शरीरावयवाच्च इति यत् प्रत्ययविधायकं सूत्रमस्ति तस्य अपवादः अस्ति। तर्हि जिह्वामूल शब्दाभ्यां जिह्वामूल तथा अंगुल शब्दाभ्यां भवार्थे छप्रत्ययः भवति। छप्रत्ययस्य इ आदेशः भवति। छप्रत्ययः भवति तस्य इ आदेशः भवति। छप्रत्ययः भवति इ आदेशः भवति। जिह्वामूल शब्दात् छप्रत्ययः जिह्वामूले भवम् इत्यर्थे जिह्वामूलीयं वयं जानीमः न। यदा जिह्वामूलः वर्णः अस्ति खलु, जिह्वामूलीय वर्णः अस्ति खलु, कुबत्मानीय जिह्वामूलीयम् इति। तत्र जिह्वामूले भवम् इति अर्थे जिह्वामूलीयम् इति छप्रत्ययः भवति चेत् इ आदेशः जिह्वामूल ईय यस्यति चेत् अकारलोपः जिह्वामूल ईय जिह्वामूलीय सुप्रत्ययमादेशे पूर्वरूपे जिह्वामूलीयम् इति रूपम्। अङ्गुलीयम् इति अपरं रूपम्। अङ्गुल्यां भवम् इत्यर्थे अङ्गुलीयम् अंगुल्यां भवम् इति अंगुल्यम्। एकनिमेषः। अग्रिमं सूत्रं वर्गान्तात् च वर्गान्तात् वर्गशब्दः अन्ते भवति तेषां वर्गान्तात् इति छप्रत्ययः एव पूर्वसूत्रात् छप्रत्ययः इति अनुवर्तते। छप्रत्ययः विधेयांशः वर्गान्तात् च। तत्र भवः शेषे तद्धितः ज्ञातप्रातिपदिकात् इति सर्वं यथा पूर्वं वयं वदामः खलु। कवर्गीयं चवर्गीयम् इत्यादि प्रयोगाः यदा भवन्ति तथा अस्ति। तत्र कवर्गीयं तत्र
पश्यतु कवर्गे भवम् वयं वदामः कवर्गीयः वर्णः चवर्गीयः वर्णः इत्यादिकं यदा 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 तदा भवति तथा अत्र किं भवति कवर्गे भवः कवर्गे भवम् वर्गान्तात् च इति सूत्रार्थः स्पष्टः वर्गान्तात् ये ये शब्दाः भवति तत्रापि एवमेवं भवति इत्यर्थः तत्र वर्गान्तशब्दात् कादिवर्गे भवम् इत्यर्थः कवर्गीयं का आदिवर्गे भवम् इत्यर्थे कवर्गीयम् इति अस्ति का कवर्गे भवम् का आदिवर्गे भवम् कवर्गीयं कवर्गशब्दः कवर्गशब्दात् किं भवति कवर्गशब्दात् छ प्रत्ययः भवति कवर्ग छ अन्य सर्वं समानं कवर्गीय कवर्गीय इति भवति अशब्दे यत् खावन्यतरस्याम् इति अग्रिमं सूत्रम् अशब्दे यत् खावन्यतरस्याम् इति सूत्रम् अशब्दे तत्र कोऽपि शब्दः इति तथा नास्ति चेत् यदा वयम् उक्तवन्तः न पूर्वं कवर्गः चवर्ग इत्यादि अत्र अशब्दे यदा यत्र शब्दः तथा नास्ति अन्यत् भवति चेत् अशब्दे तत्र शब्देतर तत्र भवति चेत् किं भवति तत्र प्रत्ययत्रयं भवति तत्र आहत्य यत् भवति किं किं के प्रत्ययाः भवन्ति इति पश्यतु तत्र यत् प्रत्ययः भवति विकल्पेन खप् प्रत्ययः भवति यत् खौ अशब्दे यत् खौ अन्यतरस्याम् इति परिच्छेदः तत्र अशब्दे यत् खौ अन्यतरस्याम् अशब्दे यत् खौ अन्यतरस्याम् यत् खौ इति भवति पक्षे पूर्वसूत्रेण छ प्रत्ययोऽपि भवति विकल्पेन अर्थात् यत्र अशब्दे अशब्दे वर्गान्ते अशब्दः परन्तु वर्गान्तः तत्र चवर्ग कवर्गादिशब्दरहितः भवति भिन्नवर्गः भिन्नशब्दः भवति तत्र किं भवति छ प्रत्ययः अपि भवितुमर्हति यत् प्रत्ययः अपि भवितुमर्हति खप् प्रत्ययः अपि भवितुमर्हति